हतिः ॐ साङ्ग्रहण्येष्यायजते इमान् जनतागुम् सङ्गृह्णानीति द्वादशारत्नीरसना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रम् भवति चित्रम् वा एतत्कर्म यदस्वमेधः समृद्ध्यै पुण्यनामदेव यजनमध्यवस्यति पुण्यामेव तेन कीर्तिमभिजयति अवदाति ऋत्विजः समावहन्त्यासु ब्रह्मण्यायाः सुवर्गस्य लोकस्य समष्ट्यै केशश्मश्रुवपते नखानि निकृन्दते तदो धावते स्नाति अहदम् वासः परिधत्ते पाप्मनोपहत्यै वाचम् यत्त्वोपवसते स्वर्गस्य लोकस्य गुप्त्यैः रात्रिम् जागरयन्त आसते सुवर्गस्य लोकस्य समष्ट्यै चतुष्टय्य आपो भवन्ति चतुस्रभो वा अश्वप्राजापत्यः समृद्ध्यै तादिभ्यः समावृता भवन्ति दिक्षु वा आपः अन्नम् वा आपः अद्यो वा अन्नम् जायते यदेवाद्योऽन्नम् जायते तदवरुन्धे तासु ब्रह्मौ धनम् पचति रेत एव तद्धदाति चतुःशरावो भवति दिक्ष्वेव प्रतितिष्ठति उभयतो रुक्मौ भवतः उभयत एवास्मिन् रुचम् ददाति उद्धरतिषु तत्त्वाय सर्विष्वान् भवति मेध्यत्वाय चत्वार आर्षेया प्राश्नन्ति दिशामेव ज्योतिषि जुहोति चत्वारि हिरण्यानि ददाति दिशामेव ज्योति गृह्यवरुन्धे यदाज्यमुच्छिष्यते तस्मिन् रसनान्युनक्ति प्रजापतिर्वावोधनः रेत आज्यम् यदाज्ये रसनान्युनक्ति प्रजापतिमेव रेतसा समर्थयति गर्भमयी रसना भवति बहुवा एष कुचरो मेध्यमुपगच्छति यदश्वः पवित्रम् वै दर्भाः यद्दर्भमयी रसना भवति पुनात्येवैनम् पूतमेनम् मेध्यमालभते अश्वस्य वा आलब्धस्य महिमोदक्रामत् स महद्विज प्राविशत् तन्महद्विजाम् महद्वित्वम् यन्महद्विज प्राश्नन्ति महिमानमेवास्मिन् तद्धदति अश्वस्य वा आलब्धस्य रेतमुदक्रामत् तत्सुवर्णगुम् हिरण्यमभवत् यत्सुवर्णगुम् हिरण्यम् ददाति रेत एव तद्धदाति ओदने ददाति रेतो वा बोधनः रेतो हिरण्यम् रेतसैवास्मिन् रेतो ददाति यो वै ब्रह्मणे देवेभ्यः प्रजापतये प्रतिप्रोच्य स्वम् मेध्यम् बध्नाति आदेवताभ्यो पृच्छ्यते पापीयान् भवति यः प्रतिप्रोच्य न देवताभ्य आवृच्यते वसीयान् भवति यदाह ब्रह्मन्न स्वम् मेध्यम् वंस्यामि देवेभ्यः प्रजापतये।